नमस्काराः सुहृदः सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे अद्य 19विंशाधिकद्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे हुएय स्पर्धायां शब्दे च इति धातोः सर्वेषां लकाराणां रूपाणि तत्र तत्र लकारे साधयित्वा प्रदर्शितानि। ततः अग्रे अद्य वदधातोः तदनन्तरं श्वीधातोश्च रूपाणि वक्तुं प्रयत्यते। अथ द्वौ परस्मैपदिनौ इति ग्रन्थे लिखितम्। अग्रे द्वौ धातु वदधातुः श्वीधातुश्च एतौ द्वावपि धातु परस्मैपदिनौ स्तः। इतः पूर्वम् उभयपदिनः आगताः स्वरितेत्वाच्च नीत्वाच्च। इमौ अवशिष्टौ द्वादिगणस्य द्वावपि धातु परस्मैपदिनौ एव स्तः। तत्र प्रथमो वर्तते वद व्यक्तायां वाचि स्पष्टोच्चारणे अज्झल वर्ण प्रविभाग पूर्वक स्पष्ट वाण्यां वाणी प्रयोगे अयं धातुः वर्तते। वदति अस्य धातोः प्रयोगः अपि प्राचुर्येण भवति। उच्चारणे अर्थे सर्वाधिकः प्रयोगः अस्यैव धातोः क्रियते अस्माभिः। वद सः किं वदति, भवान् किं वदति। अयं धातुः सेट् वर्तते। दकारान्तेषु अनिट्कारिकासु अस्य पाठो नास्ति। अद क्षुद खिद छिद तुद नुद पद्य भिद विद्यतिर् विनद शद शदी स्विद्यति स्कन्दी आदि एतेषु अयं नागतः। अतः अयं सेट् वर्तते। इदागमो भवति नित्यं सर्वत्र लकारेषु। इदानीं रूपाणि वक्तव्यानि। लटि वदति वदतः वदन्ति वदसि वदथः वदथ वदामि वदावः वदामः। लिटि एकवचनेषु तिपि सिपि मिपि च अभ्यासस्य सम्प्रसारणं भवति। लिट्यभ्यासस्योभयेषाम् इति सूत्रेण अभ्यासे वकारस्य सम्प्रसारणे उकारादेशो भवति। सम्प्रसारणाच्च इति पूर्वरूपे अभ्यासे उ इति रूपं भवति। कित्सु तु प्रत्ययेषु द्विवचनेषु बहुवचनेषु च द्वित्वात् प्रागेव वचिस्वपि यजादीनां किति इति यजादित्वात् पूर्वं सम्प्रसारणं भवति। तदनन्तरं पुनः प्रसङ्गविज्ञानात् सिद्धम् इति परिभाषया द्वित्वं भवति। सम्प्रसारणे कृते वद इत्यस्य उद इति रूपं भवति। तस्य द्वित्वे उद उद एवं भवति। हलादिशेषे उ उद उकारयोः सवर्णदीर्घे ऊद इति रूपं भवति। प्रथम पुरुषैकवचने तिपः स्थाने णलादेशे नलः णित्वात् तस्मिन् परे वद इत्यस्य उपधायाः अकारस्य अत उपधायाः इति वृद्धिर्भवति। उत्तम पुरुषैकवचने नलः वैकल्पिकणित्वात् णित्वपक्षे वृद्धिः णित्वाभावपक्षे वृद्ध्यभावः। एवञ्च लिटि लकारे रूपाणि भवन्ति। उवाद ऊदतुः ऊदुः उवदिथ ऊदथुः ऊद
उवाद उवद ऊदिव ऊदिम। लुटि धातोः षट्कत्वात् तासः इडागमे वदिता वदितारौ वदितारा वदितासि वदितास्थः वदितास्थ वदितास्मि वदितास्वः वदितास्मः। लृटि वदिष्यति वदिष्यतः वदिष्यन्ति वदिष्यसि वदिष्यथः वदिष्यथ वदिष्यामि वदिष्यावः वदिष्यामः। लोटि वदतु वदतात् वदतां वदन्तु वद वदतात् वदतं वदत वदानि वदाव वदाम। लुङि अवदत् अवदताम् अवदन् अवदः अवदतं अवदत अवदम अवदाव अवदाम। विधिलिंगि वदेत वदेतां वदेयुः वदेः वदेतं वदेत वदेयं वदेव वदेम। आशीर्लिंगि यासुटः कित्वात् वचिस्वपि यजादीनां किति इति संप्रसारणं भवति। पूर्वरूपे उद इति धातुरूपं जायते, अतः रूपाणि भवन्ति उद्यात् उद्यास्ताम् उद्यासुः उद्याः उद्यास्तम् उद्यास्त उद्यासम् उद्यास्व उद्यास्म। लुङि सिचः इडागमे धातोः अकारस्य हलन्तलक्षणायां वृद्धौ प्राप्तायां तस्याः वृद्धेः नेति इति निषेधे पुनः अतो हलादेर्लघोः इति अकारेण अकारस्य विकल्पेन वृद्धौ प्राप्तायां तां वृद्धिं विकल्पेन प्राप्तां वृद्धिं बाधितुं सूत्रे वदग्रहणं पृथक् कृतं। वदग्रहणं कृतं किमस्ति सूत्रं वद व्रज हलन्तस्याचः। वदधातुः अपि हलन्तः एव अस्ति, हलन्तत्वात् एव वृद्धिः भविष्यति। किमर्थं पुनः वदग्रहणं? अतो हलादिर्लघोः इति विकल्पेन प्राप्तां वृद्धिं बाधितुं पृथक् वदग्रहणं व्रजग्रहणं कृतम्। अतः वदग्रहण सामर्थ्यात् नित्यम् एव अस्य वृद्धिर्भवति अकारस्य आकारः। तेन रूपाणि भवन्ति लुङि अवादीत् अवादिष्टाम् अवादिषुः अवादीः अवादिष्टम् अवादिष्ट अवादिशम् अवादिष्व अवादिष्म। हितोपदेश प्रभृतिषु ग्रन्थेषु कथायां अस्य वदधातोः लुङः लकारस्य प्रयोगः प्राचुर्येण दृश्यते। सोवादीत् एवं लङः अपि सोवदत् कथा श्राव्यते, तत्र एवं प्रकारेण उच्यते। लृङि अवदिष्यत् अवदिष्यताम् अवदिष्यन् अवदिष्यः अवदिष्यतम् अवदिष्यत अवदिष्यम् अवदिष्याव अवदिष्याम। वदव्यक्तायां वाचि अच्छ वदति वदति इति लटि लकारे अच्छ इति अव्ययस्य प्रयोगः कृतः ग्रन्थकारेण। किमर्थम्? अस्य अच्छ इति अव्ययस्य अच्छ गत्यर्थ वदेषु इति सूत्रेण वदधातौ वदधातु संनियोगे किं भवति? गतिसंज्ञा भवति। गतित्वात् ते प्राक् धातोः ते गत्युपसर्गसंज्ञकाः धातोः प्रागेव प्रयोक्तव्याः इति सूत्रेण अस्य अच्छ इति अव्ययस्य
गतित्वात् धातोः प्रागेव प्रयोगो भवति, न तो परः प्रयोगो भवति। अच्छा वदति, वदति अच्छा इति न, तत् सूचयितुम् इदं वाक्यम् अत्र उल्लिखितम्। अच्छा वदति, अच्छा अर्थात् अभिमुखम्, आभिमुख्यार्थकम् अव्ययम् इदं वर्तते। अग्रे उवाद उदतुः लिटि लकारे रूपद्वयम् उक्तं प्रथम पुरुषे। उवदिथ षेट्कत्वं दर्शयितुं मध्यम पुरुषैकवचने प्रयोगः। वदिता लुटि लकारे। अग्रे उद्यात् आशीर्लिङ्गि। वदब्रजेति वृद्धिः अवादीत् लुङि लकारे। अन्येषु लकारेषु सर्वाणि रूपाणि अस्माभिः निगदितानि एव। अग्रे धातुः वर्तते अयं भ्वादिगणस्य अन्तिमः धातुः। दशाधिकसहस्रतम संख्यकः। टु ओष्वि गतिवृद्ध्योः श्वी धातुः वर्तते। तत्र इत्संज्ञकः टुः अस्ति। आदरी टुडवः इत्संज्ञा भवति। ओकारश्च इत् वर्तते। उपदेशे जनुनासिक इत् इति इत्संज्ञा भवति। श्वी धातुरस्ति। लटि लकारे लटि तिपि शपि गुणे अयादेशे। शपि परे श्वी धातोः इकारस्य गुणः एकारो भवति। सार्वधातुकार धातुकयोः एकारस्य अयादेशो भवति। अतः रूपाणि भवन्ति श्वयति श्वयतः श्वयन्ति श्वयसि श्वयथः श्वयथ श्वयामि श्वयावः श्वयामः। लिटि लकारे तिपि सिपि मिपि अकित्सु प्रत्ययेषु द्वित्वात् प्राक् तु संप्रसारणं न प्राप्तं। द्वित्वानन्तरम् अभ्यासस्य संप्रसारणं प्राप्तं भविष्यति। द्वित्वात् प्राक् संप्रसारणं प्राप्तं नास्ति। किन्तु कित्सु प्रत्ययेषु द्विवचनेषु बहुवचनेषु च द्वित्वात् प्रागेव वचिस्वपि यजादीनां तिथि। यजादेः अयम् अन्तिमः धातुः। यजादित्वात् संप्रसारणं प्राप्तम् अस्ति। अकित्सु तिप्सिप् मिप्सु संप्रसारणम् अप्राप्तं द्वित्वात् प्राक्। कित्सु तसादिषु संप्रसारणं नित्यं प्राप्तं वचिस्वपि इति सूत्रेण यजादित्वात्। तत्र उभयत्रापि संप्रसारणं विकल्पेन विधातुं सूत्रम् उपन्यस्यते। किमस्ति सूत्रं? विभाषा श्वेः। अनेन सूत्रेण किं क्रियते? श्वी धातोः संप्रसारणं विकल्पेन विधीयते द्वित्वात् प्रागेव सर्वेषु प्रत्ययेषु, कित्सु अपि अकित्सु अपि। तत्र अकिद् विषये अप्राप्त संप्रसारणस्य विधिः, किद् विषये नित्य प्राप्त संप्रसारणस्य विधिः। अतएव इयं विभाषा प्राप्ता प्राप्त विभाषा भवति। तर्हि श्वी धातोः लिटि लकारे प्रथम पुरुषैकवचने लटः स्थाने तिवादेशे तिपः स्थाने अणालादेशे अनुबन्धलोपे श्वी अ इत्यत्र द्वित्वं प्राप्तमस्ति। संप्रसारणं तु अत्र प्राप्तं नास्ति। यदा द्वित्वं भविष्यति तदा पूर्वस्य अभ्याससंज्ञायाम् अभ्यासस्य संप्रसारणं प्राप्तुं शक्येत, परन्तु द्वित्वं बाधित्वा पूर्वमेव संप्रसारणं विकल्पेन विधीयते अनेन सूत्रेण विभाषा श्वेः। किं भवति अनेन सूत्रेण? संप्रसारणं भवति। संप्रसारणपदम् अनुवृत्तं भवति पूर्वमेव
कतिपयेषु सूत्रेषु उक्तमेव शङः संप्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रात् संप्रसारणं पदम् अनुवृत्तं। कुत्र भवति संप्रसारणं? लिटि यङि च। कुतः आगतम् इदं लिटि इति यङि च इति? लिड् यङोश्च इति पूर्वसूत्रस्य अनुवृत्त्या। अस्मात् सूत्रात् पूर्वं सूत्रमस्ति लिड् यङोश्च, तेन प्यायः स्थाने पि इति आदेशो विधीयते। तत् सूत्रम् अनुवृत्तम्, अतः अर्थो जातः लिटि यङि च। किं भवति? श्वेः संप्रसारणं विकल्पेन भवति। श्वयतेः संप्रसारणं भाष्यात् लिटि यङि च। अनेन सूत्रेण णलि अपि द्वित्वं बाधित्वा पूर्वं संप्रसारणं भवति। श्वी इत्यत्र यण् वर्तते वकारः, तस्य स्थाने संप्रसारणं भवति उकारः। संप्रसारणे कृते किं रूपं जातं? शु इ इकारस्य संप्रसारणाच्च इति पूर्वरूपे धातुरूपं जातं शु इति। तो संप्रसारण पक्षे सर्वेषु प्रत्ययेषु, सर्वेषु वचनेषु, सर्वेषु पुरुषेषु शु इति रूपं जातं। पुनः प्रसंग विज्ञानात् शु इत्यस्य द्वित्वं भवति। द्वित्वे कृते शु शु अ। णलि परे शु इति उकारस्य उत्तरखण्डे वृद्धिः, उकारस्य वृद्धिः औकारः, तस्य आवादेशः। किं रूपं जातं? शुशाव। अतुसादिषु द्विवचन बहुवचन प्रत्ययेषु प्रत्ययानां कित्वात् न गुणः नापि वृद्धिः। तर्हि किं भवति? उकारस्य प्राप्तं यणादेशं बाधित्वा उवङ्गादेशो भवति। अचिष्णु धातुभ्रुवां यो ऋयङुवङौ इति सूत्रेण उकारस्य उवङ्गादेशे द्विवचने रूपं भवति शुशुवतुः, बहुवचने शुशुभुः, मध्यमपुरुषैकवचने सिपः स्थाने थलादेशे तस्य इडागमे अयं श्वी धातुरपि सेट् वर्तते। अजन्तेषु ये सेटः धातवः सन्ति ते परिगणिताः सन्ति। ऊदृढिदन्तैर्यौति रूक्ष्णु शीं स्नु नु क्षु श्वी डिं श्री मृग्भ्या च विनयिकाचो जन्तेषु निहताः स्मृताः। तत्र श्वीः पठितः अस्ति, अतः अयं सेट् वर्तते। थलः इडागमो भवति। तर्हि इडागमे कृते किं रूपं जातं? शु इत्यस्य द्वित्वे शु शु इथ। उकारस्य उत्तरखण्डे गुणः सार्वधातुकार्धातुकयोः ओकारः, तस्य अवादेशः। किं रूपं जातं? शुशविथ। एवं प्रकारेण सर्वाणि रूपाणि इत्थं भवन्ति। शुशाव, शुशुवतुः, शुशुभुः, शुशविथ, शुशुवथुः, शुशुव, शुशाव, शुशव, शुशुविव, शुशुविम। एतानि रूपाणि संप्रसारण पक्षे जातानि। संप्रसारणं तु विकल्पेन भवति। संप्रसारणाभावपक्षे कानि रूपाणि? संप्रसारणाभावपक्षे श्वी इत्यस्य द्वित्वं भवति। श्वी श्वी इति रूपं भवति। तत्र लिट्यभ्यासस्योभयेषाम् इति सूत्रेण अभ्यासस्य संप्रसारणं प्राप्तं भवति। तस्य अभ्यास संप्रसारणस्य निषेधार्थं वार्तिकम् अस्ति। किमस्ति वार्तिकं? श्वयतेर्लिट्यभ्यासलक्षणप्रतिषेधः। श्वयतेः श्वी धातोः लिटि लिटि लकारे अभ्यासलक्षणं प्रतिषेधः। अभ्यासलक्षणस्य संप्रसारणस्य निषेधो वक्तव्यः। अर्थात
अभ्यासस्य संप्रसारणं न भवति। लिट्यभ्यासस्योभयेषाम् इति सूत्रम् अत्र न प्रवर्तते। अतः अभ्यासे श्वी इत्यस्य हलादिशेषे कृते किं रूपम् अवशिष्यते? शी। उत्तरखण्डे श्वी, शी श्वी। प्रथम पुरुषैकवचने अणलि अणित्वात् इकारस्य वृद्धिः, ऐकारः, ऐकारस्य आयादेशः, तेन किं रूपं जातं? शेष्वाय। अतुसादिषु कित्सु गुणाभावात् तत्र श्वी इति इकारस्य यङ्-आदेशो भवति। यङ्-आदेशे कृते रूपं भवति शेष्वेयतुः। एवं च सम्प्रसारणाभावपक्षे लिटि लकारे सर्वाणि रूपाणि इत्थं भवन्ति। शेष्वाय, शेष्वेयतुः, शेष्वेयुः, शेष्वइथ, शेष्वेयथुः, शेष्वीय, शेष्वाय, शेष्वय, शेष्वीव, शेष्वीम। तदेतत् ग्रन्थे लिखितं श्वयतेर्लिट्यभ्यासलक्षणं प्रतिषेधः तेन लिट्यभ्यासस्य इति सम्प्रसारणं न शेष्वाय शेष्वेयतुः। रूपद्वयं लिटः सम्प्रसारणाभावपक्षे रूपं लिखितम्। अन्यानि सर्वाणि रूपाणि अस्माभिः निगदितानि। धातुः सेट् वर्तते, अतः लुटि लकारे रूपाणि भवन्ति। तासः इडागमे धातुः इकारस्य गुणे आयादेशे श्वयिता, श्वयितारौ, श्वयितारः, श्वयितासि, श्वयितास्थः, श्वयितास्थः, श्वयितास्मि, श्वयितास्वः, श्वयितास्मः। लिटि श्वयिष्यति, श्वयिष्यतः, श्वयिष्यन्ति, श्वयिष्यसि, श्वयिष्यथः, श्वयिष्यथः, श्वयिष्यामि, श्वयिष्यावः, श्वयिष्यामः। लोटि श्वयतु, श्वयतात्, श्वयतां, श्वयन्तु, श्वय, श्वयतात्, श्वयतं, श्वयत, श्वयानि, श्वयाव, श्वयाम। लङि अश्वयत्, अश्वयताम्, अश्वयन्, अश्वयः, अश्वयतम्, अश्वयत, अश्वयम्, अश्वयाव, अश्वयाम। विधिलिङ्गि श्वयेत्, श्वयेताम्, श्वयेयुः, श्वयेः, श्वयेतम्, श्वयेत, श्वयेयम्, श्वयेव, श्वयेम। अग्रे आशीर्लिङ्गि तत्र यासुटः कित्वात् वचिस्वपि यजादीनां किति इति सम्प्रसारणं भवति। तत्र तु विभाषा श्वेः इति सूत्रं न प्रवर्तते। कुतः? तत् सूत्रं लिटि प्रवर्तते, यङि च। वचिस्वपि इत्यनेन धातोः सम्प्रसारणे पूर्वरूपे कृते शु इति रूपं जातं। तस्य उकारस्य यादौ प्रत्यये परे दीर्घो भवति। अकृत् सार्वधातुकयोर्दीर्घः, तेन रूपाणि भवन्ति शूयात्, शूयास्तां, शूयासुः, शूयाः, शूयास्तं, शूयास्त, शूयासं, शूयास्व, शूयास्म। आशीर्लिङ्गि रूपाणि उक्तानि। अग्रे लुङि लकारे। लुङि लकारे श्वी धातोः लुङि अडागमे प्रथम पुरुषैकवचने तिवादेशे चिलि लुङि इति चिलौ, चिलेः स्थाने चिलेः सिच् इति सिजादेशे प्राप्ते तं बाधित्वा चिलेः स्थाने अङादेशो भवति विकल्पेन। सूत्रं पूर्वम् आगतम् अस्ति। ज्री स्तन्भु मृचु ग्लुचु ग्रुचु ग्लुचु ग्लुञ्चु श्विभ्यश्च। तत्र श्वी धातुः पठितः। श्वी धातोः परस्य चिलेः स्थाने विकल्पेन अङ् भवति। अङि कृते किं रूपं जातम्? अश्वी अ त। श्वी धातोः इकारस्य स्थाने अकारादेशं विधातुं सूत्रम् उपन्यस्यते श्वयतेरः। अत्र सूत्रे पदद्वयं वर्तते। श्वयतेः अह। श्वयतेः इति श्वयति शब्दस्य षष्ठ्येकवचनम्, अह इति अकारस्य प्रथमैकवचनं।
सूत्रस्य अर्थो जाता है श्वयतेः इकारस्य अकारः स्यात्। इकारस्य इति तु अलोन्त्य परिभाषया लब्धं। श्वी इत्यत्र यः अन्त्यः वर्णः इकारः तस्य इकारस्य स्थाने अकारादेशो भवति। अङि ऋदृशोङि गुणः इति सूत्रात् अङि इति पदम् अनुदितम्। अङि प्रत्यये परतः श्वी धातोः इकारस्य स्थाने अकारादेशो भवति। अत्र अङ् परः अस्ति, तस्मिन् परे इकारस्य अकारादेशे कृते किं रूपं जातम्? अश्व अत। श्व इति अकारस्य ततः परस्य अङः अकारस्य किं भवति? अतो गुणे अपदान्तात् अकारात् गुणे परतः पररूपम् एकादेशं भवति। द्वयोः अकारयोः स्थाने पररूपम् अकारो भवति। अत्र अतो लोपः इति लोपो न प्रवर्तते। तस्य सूत्रस्य अर्थः अस्ति आर्त् धातुकोपदेशकाले यद् अकारान्तं तस्य अकारस्य लोपो भवति। अत्र आर्त् धातुक प्रत्ययः अस्ति अङ्, तस्य अङः उपदेशकाले स्वी इति वर्तते, इकारान्तं न तु अकारान्तं रूपम् अस्ति। अतः अतो लोपः इत्यस्य अप्रवृत्त्या द्वयोः अकारयोः प्राप्तं सवर्णदीर्घं बाधित्वा अतो गुणे इति किं भवति? पररूपं भवति। पररूपे कृते रूपाणि जायन्ते। अश्वत् अश्वताम् अश्वन्, अश्वः अश्वतम् अश्वत, अश्वम् अश्वाव अश्वाम। एतानि रूपाणि अङ्गादेशपक्षे सन्ति, किन्तु अङ्गादेशो विकल्पे न भवति। यदि अङ्गादेशो न भवति तर्हि किं भवति? तदा उच्यते विभाषाद्धेट्श्वयोः इति चङ्। अङ्गादेशाभावे चङादेशो भवति। सूत्रमस्ति विभाषाद्धेट्श्वयोः। धेट् धातोः श्वी धातोश्च परस्य क्लेः स्थाने चङादेशो भवति। सोऽपि विकल्पे नैव भवति। यथा अङ्गादेशः विकल्पे न भवति तथा चङादेशोऽपि विकल्पे नास्ति। तो भवतु चङादेशपक्षे रूपं साधनीयं। चङादेशे कृते अनुबन्धलोपे अश्वी अत। अत्र चङि इति सूत्रेण धातोर्द्वित्वं भवति। चङि प्रत्यये परे धातोर्द्वित्वं भवति। श्वी इत्यस्य द्वित्वे कृते पूर्वस्य अभ्यास संज्ञायां हलादिशेषेण वकारलोपे किं रूपं जातम्? अशिश्वी अत। श्वी इति धातोः इकारस्य यणं बाधित्वा इयङादेशो भवति। अचिष्णु धातु ब्रवाम इति सूत्रेण। तेन रूपाणि भवन्ति चङादेशपक्षे अशिश्वीयत्, अशिश्वीयताम्, अशिश्वीयन्, अशिश्वीयः, अशिश्वीयतम्, अशिश्वीयत, अशिश्वीयम्, अशिश्वीयाव, अशिश्वीयाम। विभाषाद्धेट्स्यो इति चङ् इयङ्। अशिश्वीयत् अशिश्वीयताम् रूपद्वयं लिखितम्। चङोपि चङपि चङपि विकल्पे न भवति। चङादेशाभावपक्षे क्लेः स्थाने सिजादेशो भविष्यति। धातुः सेट् वर्तते, सिचः इडागमो भविष्यति। तेः इकारस्य लोपे अप्रिक्तः इडागमो भवति। तर्हि किं रूपं जातम्? अश्वी ईस ईत, इट इति इति सलोपे इटः इकारस्य ईटश्च ईकारस्य द्वयोः स्थाने सवर्णदीर्घः एकादेशो भवति। श्वी इत्यस्य सिचि वृद्धिः परस्मैपदेषु इत्यनेन इगन्तम् अङ्गम् अस्ति श्वी इति। तस्य परस्मैपद परके सिचि परे वृद्धिः प्राप्ता भवति। इकारस्य स्थाने वृद्धिः ऐकारादेशः प्राप्तो भवति। तस्याः वृद्धेः निषेधो भवति। केन सूत्रेण? वृद्धिर्निषेधः केन सूत्रेण? हम्यन्तक्षण श्वास जागृणेष्वेदिताम्। तत्र एदित् शब्दात् प्राक् श्वी वर्तते। श्वी एदित् श्वेदित्। श्वी धातोः वृद्धेः निषेधो जायते। वृद्धेर्निषेधे सति इकारस्य गुणो भवति।
सिचि परे इकारस्य गुणो भवति सार्वधातुकारधातुकयोः इत्यनेन एकारः एकारस्य अयादेशः अयादेशे कृते रूपाणि भवन्ति अश्वयीत् अश्वयिष्टाम् अश्वयिषु अश्वयीः अश्वयिष्टम् अश्वयिष्ट अश्वयिषम् अश्वयिष्व अश्वयिष्मा तदेतत् सर्वं लिखितं श्वयतेरः इति सूत्रेण अकारादेशे पररूपम् अश्वत् अश्वताम् अश्वन् अङ् पक्षे विभाषा धेक्ष्वयोः इति चङ् विकल्पेन चङ् भवति चङि कृते इयङ् अशिश्रियत् अशिश्रियतां चङादेश पक्षे चङादेशा भावपक्षे हम्यन्त इति न वृद्धिः हम्यन्त क्षण इति सूत्रेण वृद्धि निषेधे गुणे कृते एकारस्य अयादेशे अश्वयीत् अश्वयिष्टाम् इत्यादीनि रूपाणि भवन्ति एवं लृङि लकारे अश्वयिष्यत् अश्वयिष्यताम् अश्वयिष्यन् अश्वयिष्यः अश्वयिष्यतम् अश्वयिष्यत अश्वयिष्यम् अश्वयिष्याव अश्वयिष्याम बृत् गणसूत्रम् अस्ति बृत् बृत् इत्यस्य अर्थः अस्ति यजादयो वृत्ताः जजदेव पूजा संगति करणदानेषु इत्यारभ्य टुओष्वि गति वृद्ध्योः इति पर्यन्तं नवधातवः यजादयः सन्ति ते सम्पूर्णाः भ्वादिस्त्वाकृतिगणः भ्वादिः वृत् न भवति यतोहि भ्वादिः आकृतिगणः अस्ति आकृत्या यः परिचीयते घोटिया प्रभृतयः आकृत्या परिचीयन्ते ते आकृतिगणाः उच्यन्ते तो भ्वादिरपि आकृतिगणः यत्र शब् रूपः आकृतिः दृश्यते स मन्तव्यः भ्वादिः तेन भ्वादेः आकृतिगण स्वीकारेण किं भवति चुलुम्पति इत्यादि संग्रहः चुलुम्पति इत्यादीनां धातूनां संग्रहो भवति चुलुम्प धातुः अस्ति धातुपाठे नास्ति पठितः परन्तु शब् विकरण विशिष्ट रूपदर्शनेन ज्ञायते यद् अयं भ्वादिरस्ति चुलुम्पति चुलुम्पतः चुलुम्पन्ति इत्यादीनि रूपाणि भवन्ति लिटि चुलूपाञ्चकार लुटि चुलुम्पिता लिटि चुलुम्पिष्यति लोटि चुलुम्पतु लङि अचुलुम्पत् विधिलिङि चुलुम्पेत् आशीर्लिङि चुलुम्प्यात् लुङि अचुलुम्पीत् दृङि अचुलुम्पिष्यत् इति भ्वादयः एकः धातुः अत्र सौत्रः अपि अस्ति सोऽपि अत्र पठनीयः ऋडिते रियङ् इति सूत्रेण सौत्रात् ऋतधातोः स्वार्थे इयङ् प्रत्ययो विधीयते यथा गुपु धीप धूप विच्छिपणिपणिभ्य आयः इत्यादि सूत्रैः आयादयः प्रत्ययाः विधीयन्ते कमेर्णिङ् इत्यनेन णिङ् विधीयते तथैव ऋडिते रियङ् इति सूत्रेण स्वार्थे इयङ् प्रत्ययो विधीयते तस्मात् इयङ् स्यात् स्वार्थे तस्मात् अर्थात् सौत्रात् ऋतधातोः स्वार्थे इयङ् प्रत्ययो भवति जुगुप्सायाम् अयं धातुरिति बहवः अनेके व्याख्याकाराः वदन्ति यत् अस्य धातोः अर्थः अस्ति जुगुप्सा निन्दा कृपायां च इत्येके अन्ये कृपायाम् अर्थे अपि स्वीकुर्वन्ति सनाद्यन्ता इति धातुत्वं ऋतधातोः ऋते रियङ् इत्यनेन इयङ् प्रत्यये किं रूपं जातं ऋतीयङ् ऋत् इति तकारान्तः अस्ति तत्र इयङ् इत्यत्र नकार अनुबन्धलोपे इय इति अवशिष्यते सम्मेलने ऋतीय इति धातुः भवति ऋतीय इत्यस्य धातुसंज्ञा केन भवति सनाद्यन्ता धातवः इत्यनेन सनाद्यन्ताः ये 12 सन्ति तेषु अयम् इयङ् अपि अस्ति सन क्यच काम्यच क्यं केशो थाचार क्विब निज यंगौ तथा यगाय इयं णिं चेति 12 सनादयः जब सनाद्यन्तत्वात् धातु संज्ञा भवति धातु संज्ञायां सत्यां सर्वेषु लकारेषु यथा भ्वादीनां तथैव अस्यापि प्रयोगो भवति इयं प्रत्ययः ङित् वर्तते ङित्वात् आत्मनेपदी भवति धातुः अतः आत्मनेपदे प्रयोगो भवति लटि ऋडितीयते लिटि ऋडितीयाञ्चक्रे
अनेकास्त्वात् आम प्रत्ययो भवति कास्य अनेका च आम वक्तव्यः। आर्ध धातुक विवक्षायां तु आयादय आर्ध धातुके वा इति इयङ् अभावे शेषात् कर्तरि इति परस्मैपदम्। आर्ध धातुकेषु लकारेषु आयादयः प्रत्ययाः विकल्पे न भवन्ति। आयादय आर्ध धातुके वा इति सूत्रेण तो आयादिषु अयम् इयङ् अपि अस्ति। आय इयङ् णिङ् एते त्रयः आयादयः सन्ति। तो आयादित्वात् इयङ् प्रत्ययान्तस्य आर्धातुकेषु लकारेषु इयङः अभावपक्षे अपि रूपं वक्तव्यं। लिट् लकारः आर्धातुक लकारः अस्ति, तत्र इयङि प्रत्यये ऋतीयाञ्चक्रे इति रूपं जातम्। इयङः अभावे ऋत धातोः केवलस्य प्रयोगो भवति, स च परस्मैपदे भवति, तेन आनर्त इति रूपं भवति। एवमेव लुटि ऋतीय धातोः ऋतीयिता, हरित धातोः अर्तिता, लृटि ऋतीयिष्यति अर्तिष्यति, लोटि ऋतीयतां, लङि आर्तीयत, विधिलिङि ऋतीयेत, आशीर्लिङि ऋतीशिष्ट इयङ् पक्षे इयङः अभावे ऋत्यात् परस्मैपदम्। लुङि आर्तीष्ट इयङ् पक्षे इयङः अभावे आर्तीत्। लृङि आर्तीष्यत् आर्तिष्यत्। एवं ऋतधातोः अपि सर्वाणि रूपाणि उक्तानि। अग्रे अदादिगणः प्रारभ्यते। भवतु पाठविरामः। ओम शान्तिः शान्तिः शान्तिः।